शिवकवचं वज्रदंष्ट्रं त्रिनयनं कालकण्ठमरिन्दमं सहस्रकरमच्युग्रं वन्दे शम्भुमुमापतिम् अधापरं सर्वपुराणगुह्यं निःशेषपापौगहरं पवित्रं जयप्रदं सर्वविपत्रमोचनं वक्ष्यामि शैवं कवचं हितायते। ऋषभ उवाच नमस्कृत्वा महादेवं विश्वव्यापिनमीश्वरं वक्ष्ये शिवमयं वर्म सर्वरक्षाकरं नृणां शुचौ देशे समासीनो यदावत्कल्पितासनः जितेन्द्रियो जितप्राणश्चिन्तयेच्छिवमव्ययम् हृत्पुण्डरीकान्तरस्सन्नि विष्टं स्वतेजसा व्याप्तनभोऽवकाशम् अतीन्द्रियं सूक्ष्ममनन्तमाद्यं ध्यायेत्परानन्दमयं महेशम् ध्यानावधूताखिलकर्मबन्धः चिरं चिदानन्दनिमग्नचेताः षडक्षरन्याससमाहितात्मा सैवेन कुर्यात्कवचेन रक्षां मां पातु देवोऽखिलदेवतात्मा संसारकूपे पतितं गभीरे तन्नाम दिव्यं वरमन्त्रमूलं धुनोतु मे सर्वमगं हृदिस्थं सर्वत्र मां रक्षतु विश्वमूर्तिः ज्योतिर्मयानन्दघनश्चिदात्मा आणोरणीयानुरुशक्तिरेकसा स ईश्वरः पातु भयादशेषात् यो भूस्वरूपेण बिभर्ति विश्वं पायात् सा भूमिर्गिरिशोष्टमूर्तिः योपां स्वरूपेण नृणां करोति सञ्जीवनं सोऽवतु मां जलेभ्यः कल्पावसाने भुवनानि दग्ध्वा सर्वाणि यो नृत्यति भूरिलीलः सकालरुद्रोऽवतु मां दवाग्नेः वात्याभिभीतेरखिलाच्च प्रदीप्तविद्युत्कनकावभासो विद्यावराभीतिकुठारपाणिः चतुर्मुखस्तत्पुरुषस्त्रिनेत्रः प्राच्यां स्थितो रक्षतु मामजस्रं कुठारकेटाङ्कुशपाशशूला कपालढक्काक्षगुणान्दधानः चतुर्मुखो नीलरुचिस्त्रिनेत्रः पायादघोरो दिशि दक्षिणस्यां कुन्देन्दुशङ्खस्फटिकावभासो वेदाक्षमाला वरदाभयाङ्कः त्यक्ष्यश्चतुर्वक्त्रवुरुप्रभावः सद्योऽधिजातोऽवतु मां प्रतीच्याम् वराक्षमालाभयटङ्कहस्तः सरोजकिञ्जल्कसमानवर्णः त्रिलोचनश्चारुचतुर्मुखो मां पायातु दीच्यां दिशि वामदेवः वेदाभयेष्टाङ्कुशपाशटङ्का कपालढक्काक्षरशूलपाणिः सितद्युतिः पञ्चमुखोऽवतात्मानाम् ईशानऊर्ध्वं परमप्रकाशः मूर्धानमव्येन्मम चन्द्रमौळिः फालं ममाव्यादधफालनेत्रः नेत्रे ममाव्याद्भगनेत्रहारी
नासां सदा रक्षतु विश्वनाथः। पायाच्छ्रुति मे श्रुतिगीतिकीर्तिः कपोलमव्यात् सततं कपाली। वक्त्रं सदा रक्षतु पञ्चवक्त्रो जिह्वां सदा रक्षतु वेदजिह्वः। कण्ठं गिरिशोऽवतु नीलकण्ठः पाणिद्वयं पातु पिनाकपाणिः। दोर्मूलमव्यान्मम धर्मबाहुः वक्षस्थलं दक्षमखान्तकोऽव्यात्। ममोदरं पातु गिरीन्द्रधन्वा मध्यं ममाव्यान्मदनान्तकारी। हेरम्बतातो मम पातु नाभिं पायात्कटिं धूर्जटिरीश्वरो मे। ऊरुद्वयं पातु कुबेरमित्रो जानुद्वयं मे जगदीश्वरो व्यात्। जङ्घायुगं पुङ्गवकेतुरव्यात् पादो ममाव्यात् सुरवन्द्यपादः। महेश्वरः पातु दिनाध्यया मे मामध्यया मेऽवतु वामदेवः। त्रिलोचनः पातु तृतीयया मे वृषध्वजः पातु दिनान्त्यया मे। पायान्निषादो शशिशेखरो मां गङ्गाधरो रक्षतु मां निशीथे। गौरीपतिः पातु निशावसाने मृत्युञ्जयो रक्षतु सर्वकालम्। अन्तःस्थितं रक्षतु शङ्करो मां स्थाणुः सदा पातु बहिस्थितं मां। तदन्तरे पातु पतिः पशूनां सदाशिवो रक्षतु मां समन्तात्। तिष्ठन्तमव्याद्भुवनैकनाथः पायाद्वजन्तं प्रमथादिनादः। वेदान्तवेद्योऽवतु मां विषण्णं मामाव्ययः पातु शिवशयानम्। मार्गेषु मां रक्षतु नीलकण्ठः शैलादिदुर्गेषु पुरत्रयारी। अरण्यवासादिमहाप्रवासे पायान् मृगव्याधवुदारशक्तिः। कल्पान्तकालोग्रपटुप्रकोपा स्फुटाट्टहासोच्छलिताण्डकोशः। घोरारिसेनार्णवदुर्निवार महाभयाद्रक्षतु वीरभद्रः। पत्यस्वमातङ्गघटावरूधिनी सहस्रलक्षायुतकोटिभीषणम्। अक्षौहिणीनां शतमाततायिनां चिन्त्यान्रूढो घोरकुठारधारया। निहन्तु दस्युन्प्रणया चाचिः ज्वलत्रिशूलं त्रिपुरान्तकस्य।
शार्दूलसिंहर्षवृकादिहिंस्रान् सन्त्रासयत्वी सदनुः पिनाकः दुःस्वप्नदुःसकुनदुर्गतिदोर्मनस्या दुर्भिक्षदुर्व्यसनदुःसह दुर्यसांसि उत्पाततापविषभीतिमसद्रहार्तिं व्याधिंश्च नाशयतु मे जगतामधीसः। ॐ नमो भगवते सदाशिवाय सकलतत्त्वात्मकाय सर्वमन्त्रस्वरूपाय सर्वयन्त्रादिस्थिताय सर्वतन्त्रस्वरूपाय सर्वतत्त्वविदूराय ब्रह्मरुद्रावतारिणे नीलकण्ठाय पार्वती मनोहरप्रियाय सोमसूर्याग्निलोचनाय भस्मोद्धूलितविग्रहाय महामणिमकुटधारणाय माणिक्यभूषणाय सृष्टिस्थितिप्रलयकाल रौद्रावताराय दक्षाध्वरध्वंसकाय महाकालभेदनाय मूलाधारैकनिलयाय तत्त्वातीताय गङ्गाधराय सर्वदेवादिदेवाय षडाश्रयाय वेदान्तसाराय त्रिवर्गसाधनाय अनन्तकोटिब्रह्माण्डनायकाय अनन्तवासुकी तक्षक कर्कोटक शङ्खकुलिकपद्ममहापद्मेत्यष्ट महानागकुलभूषणाय प्रणवस्वरूपाय चिदाकाशाय आकाशदिक्स्वरूपाय ग्रहनक्षत्रमालिने सकलाय कलङ्करहिताय सकललोकैककर्त्रे सकललोकैकभर्त्रे सकललोकैकसंहर्त्रे सकललोकैकगुरवे सकललोकैकसाक्षिणे सकलनिगमगुह्याय सकलवेदान्तपारगाय सकललोकैकवरप्रदाय सकललोकैकशङ्कराय शशाङ्कशेखराय शाश्वतनिजावासाय निराभासाय निरामयाय निर्मलाय निर्लोभाय निर्मदाय निश्चिन्ताय निरहङ्काराय निरङ्कुशाय निष्कलङ्काय निर्गुणाय निष्कामाय निरुपप्लवाय निरवध्याय निरन्तराय निष्कारणाय निरान्तकाय निष्प्रपञ्चाय निस्सङ्गाय निद्वन्द्वाय निराधाराय निरागाय निष्क्रोधाय निर्मलाय निष्पापाय निर्भयाय निर्विकल्पाय निर्भेदाय निष्क्रियाय निस्तुलाय निस्संशयाय निरञ्जनाय निरुपमविभवाय नित्यशुद्धबुद्धपरिपूर्णसच्चिदानन्दाद्वयाय परमशान्तस्वरूपाय तेजोरूपाय तेजोमयाय जय जय रुद्र महारौद्र भद्रावतार महाभैरव कालभैरव कल्पान्तभैरव कपाल मालाधर खड्वांग खड्ग चर्म पासांकुश डमरु शूलचाप बाण गदा शक्ति भिण्डिवान तोमर मुसल मुद्गर पास परिग भुषुण्डी सतग्नि चक्राद्यायुध भीषणकर सहस्रमुख दंशाकराळ वदन विकटाट्टहास विस्फारित ब्रह्मांड मंडल नागेन्द्र कुंडल नागेन्द्रहार नागेन्द्रवलय नागेन्द्र चर्मधर मृत्युंजय त्र्यंबक त्रिपुरांतक विश्वरूप विरूपाक्ष विश्वेश्वर वृषभवाहन विषविभूषण विश्वतोमुख सर्वतो मां रक्ष रक्ष ज्वल ज्वल महामृत्यु मपमृत्यु भयं नाशय नाशय चोरभय मुत्सादयोत्पादय विषसर्पभयं समय समय चोरान् मारय मारय मम शत्रुनुच्छायोच्छाटय त्रिशूलेन विदारय विदारय कुठारेण भिन्दि भिन्दि खड्गेन छिन्दि छिन्दि खड्वाङ्गेन व्यपोधय व्यपोधय मुसलेन निष्पेषय निष्पेषय बाणैः संताण्डय संताण्डय यक्षरक्षांसि भीषय भीषय अशेषभूतानि विद्रावय विद्रावय कूष्माण्डभूतबेताळ मारीगण ब्रह्मराक्षसगणान् सन्त्रासय सन्त्रासय
ममाभयं कुरु कुरु वित्तस्तं मामाश्वासय आश्वासय नरकमहाभयान् मामुद्धरोद्धर सञ्जीवय सञ्जीवय क्षुत्पृद्भ्यां मामाप्याय आप्यायय दुःखातुरं मामानन्दय आनन्दय शिवकवचेन य आमाच्छादयाच्छादय मृत्युञ्जय त्र्यम्बक सदाशिव नमस्ते नमस्ते नमः। वृषभ उवाच इत्येतत् कवचं सैवं परमं व्याहृतं मया सर्वबाधाप्रशमनं रहस्यं सर्वदेहिनां यस्सदाधारयेन्मत्या सैवं कवचमुत्तमं न तस्य जायते क्वापि भयं शम्भोरनुग्रहात् क्षीणायुः प्राप्त मृत्युर्वा महारोगहतोऽपि वा सज्जसुखमवाप्नोति दीर्घमायुष्य विन्दति सर्वदारिद्र्यशमनं सौमङ्गल्यविवर्धनं यो धत्ते कवचं सैवं सदेवैरपि पूज्यते महापातकसङ्घातैर्मुच्यते चोपपातकैः देहान्ते मुक्तिमाप्नोति शिववर्मानुभावतः त्वमपि श्रद्धया वत्सा सैवं कवचमुत्तमं धारयस्वा मया दत्तं श्रेयो ह्यवाप्स्यपि। सूत उवाच इत्युक्ता ऋषभो योगी तस्मै पार्थिवसूनवे ददौ शङ्खं महारावं खड्गं चारिनिघादनं पुनश्च भस्म सम्मन्त्र्य तदङ्गं परितोस्पृशत् गजानां 600 द्विगुणस्या बलं ददौ भस्मप्रभावात् सम्प्राप्ता बलैश्वर्या धृतिस्मृतिः स राजपुत्रसुशुभे वरदर्का इव श्रिया तमाह प्राञ्जलिं भूय स योगी नृपनन्दनम् एष खड्गो मया दत्त स्तपो मन्त्रानुभावितः सितधारमिमं खड्गं यस्मै दर्शयसे स्फुटं स सद्यो म्रियते शत्रु साक्षान्मृत्युरपि स्वयम् अस्य शङ्कस्य निर्ह्यादं ये स्पृणन्त्वी तवाहिताः ते मूर्छिताः पतिष्यन्ति न्यसशस्त्रा विचेतनाः खड्गशङ्खा विमौ दिव्यौ परसैन्या विनाशिनौ आत्मसैन्यस्वपक्षाणां शौर्यतेजो विवर्धनौ एतयोश्च प्रभावेन सैवेन कवचेन च 2,600 बलेन महतापि च भस्मधारणसामर्थ्या शत्रुसैन्यं विजेष्यसि प्राप्य सिंहासनं पित्र्यं गोप्तासि पृथिवीमिमाम् इति भद्रायुषं सम्य गनुशास्या समातृकं ताभ्यां सम्पूजितः सोधा योगीश्वरगतिर्ययो। इति श्रीस्कान्दपुराणे ब्रह्मात्तरखण्डे श्रीसिंहकवचस्तोत्रप्रभाववर्णनं नाम 12. सर्वं श्रीशिवचरणारविन्दार्पणमस्तु। लोकाः समस्ताः सुखिनो भवन्तु। ॐ शान्ति शान्ति शान्तिः।